श्रीरङ्गनाथपादुकासहस्रं पद्धति 6 अधिकारपरिग्रहपद्धतिः अनुष्टु अधिष्टे पादुका सा मे यस्या साकेतवासिभिः अन्वयव्यतिरेकाभ्यामन्वमीयदवैभवं रथोत्थता मोचितस्थिरचरानयत्नधः कोसलान् जनपदानुपास्महे येषु कांश्चन बभूव वत्सरान् दैवतं धनुजवैरिपादुका वसन्ततिलकम् साम्राज्यसम्पदिव दासजनोचिता त्वं रामेण सत्यवचसा भरताय दत्ता सत्वां निवेश्य चरणावनि भद्रपीठे पृथ्वीं बुभुजे च शोविभूतिं भोगानन्यमनसां मणिपादुके त्वं पुष्णासि हन्त भजनामनुशङ्कसिद्धान् तेनैव नूनमभवत् भरतस्य साधोरप्रार्थितं तदिह राज्यमवर्जनीयम् रामप्रयाणजनितं व्यपनीय शोकं रत्नासने स्थितवती मणिपादरक्षे पृथ्वीं निजेन यशसा विहितोत्तरीयामेकादपत्रतिलकां भवती वितेने रामाज्ञया परवती परिगृह्य राज्यं रत्नासनं रघुकुलोचितमाश्रयन्ती शुद्धां पदावनि पुनर्भवती वितेने स्वातन्त्र्यलेशकलुषां भरतस्य कीर्तिम् पौलस्त्य वीरवदनस्तपगावसानात् पुष्पाणि दण्डकवनेष्वपचेदुमिच्छोः रक्षाधुरं धृतवती मणिपादुके त्वं रामस्य मैथिलसुता सहिते प्रचारे पादावनिप्रचलचामरवृन्दमध्ये भद्रासनास्तरगदा भवती विरेचे आकीर्णदिव्यसलिले कटके सुमेरोरम्भोजिनीव कलहायितहंसयूधा मान्ये रघुद्वहपदे मणिपादुके त्वां विन्यस्य विग्रहवतीमिव राज्यलक्ष्मीम् आलोलमक्षवलयी भरतो जडावानालम्ब्य चामरमनन्यमनासिषेवे प्राप्ते दिवं दशरथे भरते विलक्षे पर्याकुलेषु परमुत्तरकोसलेषु त्वं चेदुपेक्षितवती क इवा भविष्यत् गोपायिता गुह्यसखस्य विभोः पदं तद भ्रातुर्यदम्बविरहाद् भरते विषण्णे दाक्षिण्यमाश्रितवती मणिपादुके त्वम् आसीदशेषजगदां श्रवणामृदं तद्वाचालकाहलसहं बिरुदं तदा ते राज्यं तदा दशरथादनुरामदः प्राक् बिभ्राणया चरणरक्षिणि विदखेदं तुल्याधिकारभजनेन बभूव धन्यो वंशस्त्वयाम्ब मनुवंशमहीपदीनां वर्षाणि तानि वृषलो न तपांसि तेपे बालो न कश्चिदपि मृत्युवशं जगाम
राज्ये तवाम्बरघुपुङ्गवपादरक्षे नैवापरं प्रतिविधेयमभूत्प्रसक्तं विश्वं त्वदाश्रितपदाम्बुजसम्भवायां यस्यां प्रतिष्ठितमिदं मणिपादरक्षे आसीदनन्यशरणा समये यथावत् सापि त्वया वसुमती विहितप्रतिष्ठा प्रायेण रामविरहव्यथिता तदानीमुत्सङ्गमाश्रितवती तव राज्यलक्ष्मीः तामेव देवि ननु जीवयितुं जलार्द्रामङ्गीचकार भवती भरतोपनीताम् वीरव्रतप्रणयिनि प्रथमे रघूणां प्राप्ते चिराय भरते व्रतमासिधारं त्यक्त्वा पदावनि तदा विविधान् विहारानेकासिका व्रतमपूर्वमवर्तयस्त्वं काकुत्स्थपादविरहप्रतिपन्नमौनां निष्पन्ततामुपगतां मणिपादरक्षे आश्वासयन्निव मुहुर्भरतस्तदानीं शीतैरवीजयद चामरमारुतैस्त्वां यत्र क्वचिद् विहरतोऽपि पदारविन्दं रक्ष्यं मया रघुपतेरिति भावयन्त्या निःशेषमेव सहसा मणिपादरक्षे निष्कण्टकं जगदिदं विदधे भवत्या रामं त्वया विरहितं भरतं च तेन त्रातुं पदावनि तदा यदभूत्प्रतीतं रामानुजस्य तव चाम्ब जगत्समस्तं जागर्ति तेन खलु जागरणव्रतेन अन्तःपुरे परिजनैः समयोपयादैरभ्यर्चिता भवसि या विनयोपपन्नैः सा कोसलेश्वर पदावनि भूपतीनां संखट्टनं मकुटपङ्क्तिभिरन्वभूस्त्वं प्राप्याधिकारमुचितं भुवनस्य गुप्त्यै भद्रासनं भरतवन्दितमाश्रयन्त्या मध्येऽवतीर्णमिव माधवपादरक्षे मादस्त्वयापि मनुवंशमहीपतीनाम् राजासने रघुकुलोद्वहपादरक्षे नीराजनं समभवत् समयोचितं ते श्लाघावशेन बहुशः परिपूर्णिताभिः सामन्दमौलिमणिमङ्गलदीपिकाभिः उपजाति पृथ्वीपतीनां युगपत्किरीटाः प्रत्यर्थिनां प्राणिदुमर्थिनां च प्रापुस्तदा राघवपादरक्षे त्वदीयमास्थानिकपादपीठं प्रणम्य रङ्गेश्वरपादरक्षे दूरोपनीतैरुपदाविशेषैः सभाजयन्ति स्म तदा सभायामुच्चैस्तरामुत्तरकोसलास्त्वाम् अपावृतद्वारमयन्द्रिताश्वं रङ्गेशपादावनि पूर्वमासीत् त्वया यदृच्छा सुखसुप्तपान्धं रामे वनस्तेऽपि पदं रघूणाम् अनन्यभक्तिर्मणिपादुके त्वामभ्यर्चयन् दाशरथिर्द्वितीयः
विकल्प्यमानः प्रथमेन कीर्त्या वन्द्यस्वयं व्योम सदां बभूव अरण्ययोग्यं पदमस्पृशन्ती रामस्य राज्यार्हपदे निविष्टा आस्थाननित्यासिकया निराष्टस्वर्गौ कसां स्वैरगदेर्विखातम् इन्द्रवज्रात् राजासने चेद्भवती निषण्णा रङ्गेशपादावनि तन्नचित्रं यत्राधिरूढाक्रमशः पुरा त्वामुत्तं सयन्ते रघु सार्वभौमाः उपजाति भद्रासनं चेत् परिवृत्तमासीद्देवीक्षणं दक्षिणतो मुखं ते कथं भवेत् काञ्चनपादरक्षे रामस्य रक्षो मृगया विहारः यावत्त्वया राघवपादरक्षे जिगीषिता राक्षसराजधानी मालेव तावल्लुलिदा मदान्धैरुद्यानशाखामृगयूथपैस्ते महीक्षितां राघवपादरक्षे भद्रासनस्तां भवतीं स्पृशन्तः पूर्वं तथात्वे नियतेऽपि भूय कल्याणतामानि शिरे किरीडाः अनिच्छदः पाण्डरमादपत्रं पित्रा वितीर्णं मणिपादरक्षे आसीत्त्वदर्थं विधृतेन तेन छाया समग्रा भरतस्य मौलौ रथोत्थदा पादुके रघुपतौ यदृच्छया प्रस्थिते वनविहारकौतुकाद आधिराज्यमधिगम्यते युवामक्षतं वसुमतीमरक्षतं वसन्तमालिका रघुवीरपदानुषङ्गमात्रात् परिबर्हेषु निवेशिता यदि त्वम् अधिकारदिने कथं पुनस्ते परिवारास्तव पादुके बभूवुः पुरुषार्थचतुष्टयार्थिनीनां परिषत्ते महिता वसिष्ठमुख्यैः क्रयविक्रयपट्टणं प्रजानामभवत् काञ्चन पादुके तदानीम् मनुजत्वधिरोहितेन शक्ये वपुषैकेन विरोधिनां निरासे अभजत् भरतादिभेदमीश स्वयमाराधयितुं पदावनि त्वाम् मगधाङ्गकलिङ्गवङ्गमुख्यान्विमदान् रन्ध्रगवेषिणः ससैन्यान् रघुपुङ्गवपादुके विजिज्ञे भरतशासनमुद्वहन् भवत्याः मालिनी अनितरवहनीयं मन्त्रिमुख्यैर्यदा तत्त्वयि विनिहितमासीत् सूर्यवंशाधिराज्यं रघुपतिपदरक्षे रत्नपीठे तदानीं श्रियमिव ददृशुस्त्वां सादरं लोकपालाः नर्कुटकम् परिहृतदण्डकाध्वगमनं पदरक्षिणि तत्परिणतविश्वसम्पदुदयं युवयोर्द्विदयं रघुपतिरत्नपीठमधिरुह्य तदा विदधे व्यपगतवैरिभूपनिलयं वसुधावलयम् गीति
प्राप्तोदया तदानीं किमपि तमस्तन्निराकरोद्भवती तनुरिव मनुकुलजनुषां प्रसवित्रीरत्नपादुके सवितुः इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अधिकारपरिग्रहपद्धतिषष्ठी। ॐ